श्री महादेव स्तोत्रम्। ओम श्री गणेशाय नमः। रुद्राय श्रुतिकंठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुंडाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शंकरं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगंगं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं क्षितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागांगदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः संगनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम्। रुद्राय श्रुतिकंठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुंडाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने
दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसां प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसां प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं
निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरम् यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरम् यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च
तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं
त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम्
आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च
भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेष्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेष्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं
ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं
यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः
वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतगे पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं
शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं
तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं। रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शंकरं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगंगं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं। रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च
महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्त तपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसां प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्त तपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसां प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं
प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुरमुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम् रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे श्रिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुरमुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम्
अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं। रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दंडिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यंबकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गददारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं। रुद्राय श्रुतिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च सेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेश्णे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानंगाय सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने
दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघनं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यदगङ्गं वृषध्वजम् उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विदुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधारं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणमलेपनम् आध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगीशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरम् यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनि मयोनिं निर्गुणात्मकम् असृज्यद्यस्तु भूतादीन् सप्तलोकान् सनातनान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दुरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम्।